विपञ्च्या गायन्ति विविधमपदानं पशुपतेः त्वयारब्धे वक्तुम् चलितशिरसा साधुवचने तदीयैर्माधुर्यैः अपलपिततन्त्रीकलरवां निजां वीणां वाणी निचुलयति चोलेन निभृतम् कराग्रेण स्पृष्टम् तुहिनगिरिणा वत्सलतया गिरीशेन उदस्तं मुहुः अधरपानाकुलतया करग्राह्यं शम्भोः मुखमुकुरवृन्तं गिरिसुते कथंकारं ब्रूमः तव चुबुकम् औपम्यरहितम् भुजाश्लेषान्नित्यं पुरदमयितुः कण्टकवती तव ग्रीवा धत्ते मुखकमलनालश्रियम् इयम् स्वतश्वेता काला गुरुबहुलजम्बालमलिना मृणालीलालित्यं वहति यदधो हारलतिका गले लेखास्तिस्रो गतिगमकगीतैकनिपुणे विवाहव्यानद्धप्रगुणगुणसंख्या प्रतिभुवः विराजन्ते नानाविधमधुरराग आकरभुवां त्रयाणां ग्रामाणां स्थितिनियमसीमान इव ते मृणाली मृद्वीनां तव भुजलतानां चतसृणां चतुर्भिः सौन्दर्यं सरसिजभवः स्तौति वदनैः नखेभ्यः सन्त्रस्यन् प्रथममथनात् अन्तकरिपोः चतुर्णां शीर्षाणां समम् अभयहस्तार्पणधिया